के पुनस्ते पंचजनाः नाम इति तदुच्यते प्राणादयो वाक्यशेषात्। यस्मिन् पंचजनाः इत्यतः उत्तरस्मिन् मन्त्रे ब्रह्मस्वरूपनिरूपणाय प्राणादयः पंच निर्दिष्टाः। प्राणस्य प्राणमुत चक्षुषश्चक्षुरुत श्रोत्रस्य श्रोत्रम् अन्नस्य अन्नं मनसो ये मनो विदुः इति। ते अत्र वाक्यशेषगताः सन्निधानात् पंचजनाः विवक्ष्यन्ते। कथं पुनः प्राणादिषु जनशब्दप्रयोगः? तत्त्वेषु वा कथं जनशब्दप्रयोगः? एवं तर्हि उभयोस्तुल्यप्रश्नः। समाने तु प्रसिद्ध्यतिक्रमे रूढ्यतिक्रमे समाने मतद्वये पक्षद्वयेपि समाने पूर्वपक्षे सिद्धान्ते च समाने वाक्यशेषवशात् प्राणादय एव गृहीतव्या भवन्ति। वाक्यशेष एव नियामको भवति, विनिगमकं भवति। जनसम्बन्धाच्च प्राणादयो जनशब्दभाजो भवन्ति। जनवचनश्च पुरुषशब्दः प्राणेषु प्रयुक्तः। ते वा एते पञ्च ब्रह्मपुरुषाः इत्यत्र प्राणोः पिता प्राणोः माता इत्यादि च ब्राह्मणं। समासबलाच्च समुदायस्य रूढत्वम् अविरुद्धम्। एतावत्पर्यन्तं जातं। कथं पुनरसति प्रथमप्रयोगे रूढिशक्या आश्रयितुम् इति। अत्र लोके तथा प्रयोगो नास्ति। लोके प्रथमप्रयोगो नाम लोके प्रयोगः। लोके जनशब्दस्य पञ्चजनशब्दस्य जनशब्दस्य विषये उक्तं तदस्तु। पञ्चजनशब्दस्य एवम् अर्थविशेषे रूढिरस्ति इति किल उच्यते इदानीं। कथम् एतादृशी रूढिः लोकात् ग्रहीतुं शक्यते इत्येव प्रश्नः। लोकात् कथं गृह्यते? लोकव्यवहारे नास्ति। तर्हि कथं गृह्यते? पञ्चजनाः इति शब्दः प्राणादिपरतया लोके प्रयुज्यमानो नास्ति इति चेत् तत्र समाधानं कः? जनशब्दोऽपि लोके अप्रयुज्यमान एव अस्ति। द्वितीयप्राणशब्दः साक्षिपरः एवं। प्राणस्य प्राणम् इत्यत्र प्रथमप्राणशब्दः एव गृह्यते, स एव प्राणपरः। द्वितीयप्राणशब्दस्तु आत्मपरः। सत्यम्। एवञ्च लोके व्यवहाराभावे कथं रूढिग्रहणम् इति चेत् उच्यते शक्या उद्भिदादिवत् इत्याह। उद्भिदादिपदानां यथा यागविशेषे रूढिः निर्णीयते, तत् कथम् इत्युक्ते मीमांसान्यायेन निर्णीयते। एवञ्च लोके उद्भित्पदं तथा सामान्यव्यवहारे अस्ति वा इत्युक्ते नास्ति, नापेक्ष्यते। तथापि उद्भिदादिपदानां यूपादिपदानां कथं शक्तिग्रहः दृष्टादृष्टसंस्कारगणः इति वा तादृश संस्कारविशिष्टकाष्ठविशेषः इति वा अर्थे यूपादिशब्दानां कथं शक्तिग्रहः, आहवनीयादिशब्दानां कथं शक्तिग्रहः। एवं बहवः शब्दाः वर्तन्ते वेदे एव प्रयुज्यमानाः। तर्हि शक्या उद्भिदादिवत् इत्याह। कथम् इति चेत् तत्र अनेके न्यायाः भवन्ति। प्रसिद्धार्थसन्निधाने हि अप्रसिद्धार्थशब्दः प्रयुज्यमानः समभिव्याहारात् तद्विषयो नियम्यते। यथा उद्भिदाय जेत यूपं छिनत्ति वेदिं करोति इति। उद्भिदाय जेत इत्यत्र नामधेयत्वे निमित्तं वर्तते। तर्हि तत्र समभिव्याहृतः याग एव यदा नामधेयमिति निर्णीयते, कस्य नामधेयम् इत्यपेक्षायां तत्र न्यायेन नामधेयमिति निर्णीयते। कस्य नामधेयम् इत्युक्ते समभिव्याहृतस्य यागस्य एव नामधेयं। यूपो नाम कः इति पृष्टे तत्र काष्ठविशेषोद्देशेन संस्कारविधयस्तु उपलभ्यन्ते। तर्हि यावन्तः संस्कारविधयः सन्ति तैः विधिभिः यद्यद् अनुष्ठातव्यं तज्जन्यसंस्कारविशिष्टं काष्ठम् इति निर्णीयते। यूपं छिनत्ति यूपमष्टाश्री करोति यूपमनक्ति इत्येवं दृष्टादृष्टसंस्काराः अनेके विहिताः। एतादृशविधानबलात्
तैः तद्विधिप्राप्ताः ये संस्काराः संस्कारविशिष्टं काष्ठं यूपपदार्थः इति निर्णीयते तावदेव। वेदिं करोति वेदिः इति लोकप्रसिद्धार्थे प्रयोगो नास्ति। तर्हि एतादृशशब्दानां सर्वेषां यथा रूढिग्रहः तद्वदेव अत्रापि। तथा समभिव्याहारात् इत्युक्ते केवलं सिद्धपदार्थसान्निध्येन इत्येतावन्मात्रम् अर्थो न, समभिव्याहृतविद्यादिबलात् विधयः अनेके सन्ति। आहवनीयो नाम कः इति पृष्टे संस्कृत अग्निः तावदेव। संस्कृतं काष्ठं यूपः, संस्कृतः अग्निः। कः संस्कारः तत्र विधानानि द्रष्टव्यानि तावदेव। एवं रीत्या शक्तिगृहो भवति। शक्यते, परन्तु कोशकारेणापि सः अर्थः कथं लब्धः इति उच्यते चेत् इदमेव ततो गत्वा व्यवहारादित्येव वक्तुं शक्यते। अत्र व्यवहारात् शक्तिग्रहे एव उक्तः, परन्तु लोकव्यवहारे अविद्यमानानां वेदव्यवहारात् शक्तिग्रहो भवति। वेदेपि अयं व्यवहारेव गामानया गाम्नया इति वदेव। एते सर्वे संस्काराः काष्ठविशेषमुद्दिश्य कर्तव्याः इति यदा ज्ञायते तदा तथा शक्तिग्रहो भवति। तथा अयमपि पञ्चजनशब्दः समासान्वाख्यानात् अवगतसंज्ञाभावः। समासान्वाख्यानात् समासविधायकशास्त्रात् दिक्सङ्ख्ये-संज्ञायाम् इति समासविधायकशास्त्रात् अवगतसंज्ञाभावः। संज्ञात्वे गम्यमाने एव खलु समासो विधीयते जनशब्देन। दिग्वाचकशब्दस्य संख्यावाचकशब्दस्य च जनशब्देन समासो विधीयते संज्ञायां गम्यमानायाम्। अत्र च समासस्तु अयं समासः इति तु स्वरेण ज्ञातं, तर्हि संज्ञा इत्यपि ज्ञायते इदानीं। यदि संज्ञा न स्यात् तर्हि समासो न भवति इति कृत्वा अवगतसंज्ञाभावः अवगतं संज्ञात्वं तस्य। तर्हि संज्ञीकः इति आकाङ्क्ष्यते। संज्ञाकाङ्क्षी अस्याः संज्ञायाः संज्ञीकः इत्याकाङ्क्षायां वाक्यशेषसमभिव्याहृतेषु प्राणादिषु वर्तिष्यते। वाक्यशेषेण उक्ताः ये भवन्ति तेषु अयं शब्दः वर्तिष्यते, तिष्ठति, तद्बोधको भवति। कैश्चित्तु देवाः पितरो गन्धर्वाः असुरा रक्षांसि च पञ्चजनाः व्याख्याताः। एवमपि केचन किञ्चित् नियामकमादाय व्याख्यानं कुर्वन्ति। पञ्चजनाः इत्यनेन जनशब्दस्वारस्यं पुरस्कृत्य एतेषां पञ्चानां संज्ञा इति। देवाः पितरो गन्धर्वाः असुरा रक्षांसि च पञ्चजनाः। आम्, अन्यैश्च चत्वारो वर्णाः निषादपञ्चमाः परिगृहीताः। निषादपञ्चमाः चत्वारो वर्णाः। निषादस्तु येषां ते परिगृहीताः। क्वचिच्च यत् पाञ्चजन्यया विशा इति प्रजापरप्रयोगः पञ्चजनशब्दस्य दृश्यते। तत्परिग्रहेपि इह न कश्चित् विशेषः। नाम किञ्चित् नियामकं पुरस्कृत्य अन्यैरन्यैः एवं रूपेण कल्पना कृता वर्तते। अत्र किं पाञ्चजन्यया विशा इति ऋक्संहितायां प्रयोगः। पाञ्चजन्यया विशा, तत्र प्रजापरः प्रयोगः पञ्चजनशब्दस्य दृश्यते। तत् कस्मिन् अर्थे इति तु द्रष्टव्यं। विट् शब्दः विट् इति वैश्यः इत्यर्थेपि अस्ति, प्रजापरतया अस्ति वा तर्हि तथैव। तर्हि प्रजापरतया अत्र प्रयोगः दृष्टः। तत्परिग्रहेपि इह न कश्चित् विरोधः। आचार्यस्तु न पञ्चविंशतेस्तत्त्वानाम् इह प्रतीतिरस्ति इत्येवं परतया प्राणादयो वाक्यशेषादिति जगाद। तर्हि एतेषु मध्ये यत्किञ्चित् ग्रहीतुं शक्यते इति स्थिते प्राणादयो वाक्यशेषादिति किमर्थं सूत्रं कृतम् इत्युक्ते तत्र तावदेव तत्र
पञ्चविंशतितत्त्वानाम् इह ग्रहणं न भवेत् इत्यत्रैव आग्रहः इति। कुतः तथा इत्युक्ते यत्किमपि भवतु इति कुतः उच्यते इति चेत् अन्ततो गत्वा अयं पञ्चजनशब्दः समग्रस्य जगतः उपलक्षणं पञ्चजनशब्दार्थः यः कोऽपि भवतु सः समग्रस्य जगतः उपलक्षणम् इति वक्तव्यं वर्तते। लक्षणया तत्परमिति वक्तव्यं। यथा यस्य ब्रह्म च क्षत्रं च इत्यत्र पदाभ्यां समस्तं चराचरं गृह्यते इत्युक्तम्। उपसंहर्तव्यत्वश्रवणात् समस्तचराचरस्य उपसंहारे एव अत्र विवक्षितः इत्यभिप्रायेण ब्रह्मक्षत्रपदाभ्यां चराचरस्य उपलक्षणं क्रियते। तद्वदेव अत्रापि। कुतः इत्युक्ते यस्मिन् पञ्चजना आकाशश्च प्रतिष्ठितः तमेव मन्ये आत्मानम् इत्युक्ते आत्मनि अधिष्ठिताः सर्वे आत्मानम् अधिष्ठानं कृत्वा तत्र आरोपिताः सर्वेपि पदार्थाः ग्राह्याः भवन्ति इत्यत्रैव विवक्षा। तर्हि अन्ततो गत्वा तत्परमेव खलु भवति शब्दः। तर्हि शक्त्या उपस्थापितं यत्किमपि भवतु तेन उपलक्ष्यते एव। अतः अत्र विशिष्य प्राणादय एव ग्राह्याः इत्यत्र निर्णये सूत्रकारस्य तात्पर्यं नास्ति। सूत्रकारस्यापि तात्पर्यं नास्ति। वाक्यशेषादिबलात् तेषु प्रतीयमानेषु पञ्चविंशतितत्त्वानाम् इह ग्रहणं न शक्यते इत्यत्रैव तात्पर्यम् इति। शक्यते, तत्तु शक्यते। अतएव पञ्चविंशतितत्त्वानां ग्रहणेपि इदं सम्भवति। परन्तु सम्भवति नाम अस्माकं रीत्या सम्भवति। तेषां साङ्ख्याभिमत पञ्चविंशतितत्त्वान्येव गृह्यन्ते इति उच्यते चेत् तत् साङ्ख्येन येन रूपेण अभिमतानि तानि तत्त्वानि तेषां तेन रूपेणैव ग्रहणम् इत्युच्यते चेत् इदं न शक्यते। यतः तदीयरीत्या आत्मनि अधिष्ठिताः एते न भवन्ति। आत्मा तु स्वतन्त्रः तावदेव। आत्मापि तत्र पुरुषोपि तत्र अन्तर्गतः। आम् आम्। एवञ्च अस्माकं रीत्या तत् यत्किमपि भवतु तत्र आत्मनि अधिष्ठितम् इति वक्तुं शक्यते। तेषां रीत्या अधिष्ठान आरोप्यभावः नास्ति। अधिष्ठानारोप्यभावस्तु न विवक्षितः, जगन्मिथ्यात्वादिकं न विवक्षितम् इति। अस्तु, कथञ्चित् तेषां तत्त्वानां परिग्रहेपि वाक्यस्य तात्पर्यं कथञ्चित् योजयामः। वाक्यस्य तात्पर्यं नाम आत्मनः स्वतन्त्रत्वं, तत्र अन्यत् सर्वम् आरोपितम् इत्येवं वाक्यार्थः योजयितुं शक्यते खलु इत्युक्ते सत्यं। तथा कथञ्चित् योजयितुं शक्यते चेदपि विनिगमकं यदा किञ्चित् तिष्ठति वाक्यशेषादिकं तदानीं तद् उल्लङ्घ्य यत्किञ्चित् स्मृतिप्रसिद्धं ग्राह्यम् इति तु न युज्यते इत्येवं न्यायं प्रदर्शयितुं सूत्रकारः प्राणादयो वाक्यशेषादिति आह इत्येव। भवेयुस्तावत् प्राणादयः पञ्चजनाः माध्यन्दिनानां यः अन्नं प्राणादिषु आमनन्ति आमनन्ति काण्वानां तु कथं प्राणादयः पञ्चजनाः भवेयुः अन्नं प्राणादिषु न आमनन्ति इति। अत्र कश्चित् क्लेशः। शाखाद्वयं वर्तते, माध्यन्तिनशाखा काण्वशाखा इति। तत्र माध्यन्तिनशाखायाम् इदम् उद्धृतं वाक्यं प्राणस्य प्राणं चक्षुषश्चक्षुः इति। इदं वाक्यं तत्रैव अस्ति। आम्, तत्र प्रश्नः कः, प्राणादयः पञ्चजनाः इति माध्यन्तिनानां पाठानुसारेण निर्णेतुं शक्यते। कुतः? अन्नं प्राणादिषु आमनन्ति, अन्नस्य अन्नम् इति तत्र वर्तते। परन्तु काण्वानां पाठे पञ्चपदार्थाः न निर्दिष्टाः। कुतः? अन्नस्य अन्नम् इति तत्र नास्ति। तर्हि चत्वारः एव भवन्ति पदार्थाः। तर्हि पञ्चजनाः कथं ग्रहीतुं शक्यन्ते इति। काण्वानां तु कथं प्राणादयः पञ्चजनाः भवेयुः ये अन्नं प्राणादिषु न आमनन्ति। अन्नस्य अन्नम् इति पर्यायो नास्ति इति कथनमेव नास्ति। तर्हि किं कर्तव्यम् इति इयम् अवान्तरशङ्का। अतः उत्तरं पठति ज्योतिषैकेषाम् असत्यन्ने। ज्योतिषैकेषाम् एकेषां शाखिनाम् अन्ने असति
अन्नस्य अन्नम् इति पाठो यदि न विद्यते तर्हि किं कर्तव्यं ज्योतिषा पूरणं कर्तव्यं ज्योतिषां ज्योतिः इति आदाय पूरणं कर्तव्यम् इति शक्यते तदपि शक्यते अत्र असत्यपि काण्वानाम् अन्ने ज्योतिषा तेषां पञ्चसङ्ख्या पूर्यते तेपि हि यस्मिन् पञ्चजनाः इत्यतः पूर्वस्मिन् मन्त्रे ब्रह्मस्वरूपनिरूपणायैव ज्योतिरधीयते तत्र भवदुक्तरीत्या एतस्यां शाखायां वर्तते चेत् इदम् उपसंहृत्य तत्र योजयितुं शक्यते परन्तु तदपि दूरे तदपेक्षया सन्निहितं तत्र अन्यदस्ति इति तदेव गृह्यताम् इति वक्तुम् इदम् उच्यते तत्रैव तदेव स एव न्यायः उपसंहारन्यायः छान्दोग्ये आकाशवायोः सृष्टिर्नोक्ता तैत्तिरीये तु उक्ता आत्मनः आकाशसम्भूतः इति तर्हि आकाशवायोः सृष्टिर्नास्त्येव वा इत्युक्ते अस्ति छान्दोग्ये नास्ति तैत्तिरीये तु अस्ति ततः सङ्गृह्यते ततः उपसंहारः इति उपसंहारन्यायेन गृह्यते तत्रापि कश्चित् विशेषः वक्तव्यः इति कृत्वा इदमुक्तम् उपसंहारोऽपि शाखान्तरात् उपसंहारो वा स्वस्मिन्नेव स्वसन्निधौ विद्यमानात् ग्रहणं वा इति तत्र विश्वजिन्यायापेक्षया रात्रिसत्रन्यायः बलीयान् इत्युच्यते खलु तद्वत् शाखान्तरे विद्यमानात् उपसंहारापेक्षया तत्रैव पूर्वस्मिन् वाक्ये ज्योतिषां ज्योतिः इति वर्तते तर्हि तदेव गृह्यताम् अत्र पञ्चत्वसङ्ख्यापूरणाय पञ्चपदार्थाः अपेक्षन्ते न दोषो न भवति कुतः तत्र एते पञ्चपदार्थाः विशिष्य तात्पर्यविषयाश्चेत् भवति तन्नास्ति वाक्यतात्पर्यं तु अन्यत्रैव यतः एतेषां येषां केषामपि ग्रहणेपि इदं निर्गुणब्रह्मतत्त्वप्रतिपादनपरः सन्दर्भः एव तर्हि निर्गुणे ब्रह्मसत्त्वे एतत् सर्वं समग्रं जगद् अधिष्ठितम् इति वक्तुम् आगतं वाक्यमिति कृत्वा अवान्तरवाक्यार्थे तात्पर्यं नास्ति अतः एवम् उच्यते यदि अवान्तरवाक्यार्थे तात्पर्यं वर्तते उपासनार्थम् उक्तम् उपासनाविधिरस्ति इति मन्यताम् अयम् उपासनसन्दर्भो न उपासनविधिरस्ति चेत् केषाञ्चित् तथा उपासनम् अन्येषाम् एवम् उपासनम् इति तु उपासनाभेदः स्यात् उपासना ऐक्ये विवक्षिते पदार्थभेदो नेष्यते न कर्तव्यः तर्हि शाखान्तरादेव उपसंहारः कर्तव्यो भवति तेषां रीत्या प्राणः एतेषां रीत्या ज्योतिः एतेषां रीत्या अन्नम् एतेषां रीत्या ज्योतिः इति तथा न वक्तव्यम् अत्र तु अवान्तरवाक्यार्थे तात्पर्यमेव नास्ति एतेषां समग्रजगदुपलक्षकत्वमेव वक्तव्यं तर्हि एकेपि पदार्थाः भवन्तु इति खलु पूर्वमपि उक्तं तस्मात् अवान्तरवाक्यार्थे तात्पर्याभावो निर्णीतः तथापि पञ्चत्वसङ्ख्या पूरणीया तत्तु अपेक्षते तत्पूरणाय केनचित् पदार्थेन भवितव्यं तावदेव इति कृत्वा तर्हि अयं न्यायः प्रसरति नो चेत् न प्रसरति नो चेत् शाखान्तरस्थमेव ग्राह्यं वैलक्षण्यं न भवेत् यदि उपासनस्य विवक्षितत्वं स्यात् तदत्र नास्ति अतः पूर्वस्मिन् मन्त्रे ब्रह्मस्वरूपनिर्णयायैव पश्यन्तु ब्रह्मस्वरूपनिर्णयायैव ज्योतिरधीयते अयमपि मन्त्रः ब्रह्मस्वरूपनिर्णयायैव समग्रं ब्रह्मणि अधिष्ठितम् इदं सर्वस्य अधिष्ठानम् इति रूपेण ब्रह्मस्वरूपं बोधयितुमेव अयमपि मन्त्रः प्रवृत्तः ततः पूर्वस्यापि मन्त्रस्य तत्रैव तात्पर्यम् इति निर्णीयते ततः ग्रहीतुं शक्यते नो चेत् न शक्यते एते सर्वे न्यायाः खलु तद् बोधयितुमेव एवमुच्यते पूर्वस्मिन् मन्त्रे ब्रह्मस्वरूपनिर्णयायैव ज्योतिरधीयते तद्देवान् देवाः ज्योतिषां ज्योतिः इति कथं पुनः उभयेषामपि तुल्यवदिदं ज्योतिः पठ्यमानं समानमन्त्रगतया पञ्चसङ्ख्यया केषाञ्चित् गृह्यते केषाञ्चित् न इति कथं पुनः उभयेषामपि तुल्यवदिदं ज्योतिः पठ्यमानं तत्र एकस्यां शाखायां पठ्यमानम् उभयेषां तुल्यं खलु यदा उपसंहारबलात् अत्र उक्तं चेत् तत्रापि उक्तप्रायम् इत्येव तत्र अग्निहोत्रादि कर्मणां कानिचित् अङ्गानि कस्यांश्चित् शाखायां पठितानि शाखान्तरे अन्यानि अङ्गानि पठितानि इत्युक्ते तद् उपसंहारः कर्तव्यः अयं न अतिदेशः
अतिदेशस्तु आं प्रकृतितः विकृत तत्र कर्मभेदे निर्णीते सत्येव अतिदेशः समाने कर्मणि अतिदेशो नास्ति कर्मभेदः अपेक्षते प्रकृतिः अन्यत् कर्म विकृतिः अन्यत् कर्म इदं तथा न विद्यायाः ऐक्ये निर्णीते उपसंहारः इदम् एकमेव उपासनम् एकैव विद्या इति निर्णीतं चेत् एकमेव कर्म शाखान्तरे पठितम् अग्निहोत्रम् अन्यदग्निहोत्रं वा इति चेत् न इदमेव अग्निहोत्रम् इति निर्णीतं चेत् कर्म ऐक्ये इति वद् उपनिषत्सु चेत् विद्या ऐक्ये उपासना ऐक्ये इति वक्तव्यम् तद्भिन्नं कुण्डपायिनाम् अयने अङ्गभूतं जुहोति इति विहितम् अग्निहोत्रं भिन्नं तस्मात् तत्र अतिदेशो भवति इदं तु एकस्यां शाखायां पठितम् अग्निहोत्रं शाखान्तरे तदपि एकमेव इति निर्णीते तत्र पठितानि अङ्गानि अत्रापि पठितवत् तुल्यान्येव भवन्ति इति उपसंहारन्यायः पूर्वमीमांसायामपि उक्तः तर्हि तदेव पृच्छ्यते कथं पुनरुभयेषां तुल्यवदिदं ज्योतिः पठ्यमानं समानमन्त्रगतया पञ्चसङ्ख्यया केषाञ्चित् गृह्यते केषाञ्चित् न इति अपेक्षाभेदादित्याह अपेक्षाभेदादित्युक्ते तत्र एतेषाम् अपेक्षा वर्तते केषां काण्वानां पञ्चत्वसङ्ख्या पूरणीया इति अपेक्षा अस्ति माध्यन्तिनशाखीयानाम् अपेक्षा नास्ति तत्र अन्नं पठितं पञ्चपदार्थाः पठिताः इदानीं पञ्चजनशब्देन ग्राह्याः के इति खलु आकाङ्क्षा माध्यन्तिनशाखायां तत्रैव पञ्चपदार्थाः पठिताः तर्हि तेषां पञ्चत्वसङ्ख्यापूरणं केन पदार्थेन इति आकाङ्क्षा नास्ति शान्ता काण्वानां तु पञ्चपदार्थाः न पठिताः इति कृत्वा तेषाम् आकाङ्क्षा वर्तते तस्मात् पूर्वमन्त्रात् गृह्यते किमर्थं नाम तद्देव ज्योतिषां ज्योतिः इति उभयत्र अस्ति इति चिन्तयामि द्रष्टव्यम् एकवारं तुल्यवद् इत्यस्ति तद् द्रष्टव्यम् एकवारं उभयत्र अस्ति चेदपि तथैव उभयत्र अस्ति चेदपि न गृह्यते पुस्तके पाठे द्रष्टव्यं तुल्यवत् इत्युक्तत्वात् उभयत्र न पठितं वा एवं षष्ठ्यन्तत् ज्योतिःपदोक्तं सूर्यादिकमेव ज्योतिः अत्र संख्यापूर्णाय स्वीक्रियते अस्तु माध्यन्तिनानां हि समानमन्त्रपठित प्राणादि पञ्चजनलाभात् न अस्मिन् मन्त्रान्तरपठिते ज्योतिष्यपेक्षा भवति मन्त्रान्तरेण उक्तस्य ज्योतिषः तेषां ग्रहणं नापेक्षते तदलाभात् तु काण्वानां भवत्यपेक्षा अपेक्षाभेदाच्च समानेपि मन्त्रे ज्योतिषः ग्रहणाग्रहणे मन्त्रे समानेपि उभयत्र तुल्यवत् पठितेपि मन्त्रे समानेपि इत्यस्ति तर्हि उभयत्र पठितमित्येव चिन्तयामि एवं भवति किल तत्रापि ज्योतिषां ज्योतिः इति पाठो वर्तते पूर्वमन्त्रे अत्राप्यस्ति अत्र तु गृह्यते तत्र न गृह्यते इति कुतः इत्युक्ते स्पष्टं समाधानं तु स्पष्टम् अपेक्षाभेदात् समानेपि मन्त्रे ज्योतिषो ग्रहणाग्रहणे यथा समानेप्यतिरात्रे वचनभेदात् षोडशिनो ग्रहणाग्रहणे तद्वत् अतिरात्रं समानम् एकस्यां शाखायां षोडशिनं गृह्णाति इत्यस्ति अन्यस्यां शाखायां न गृह्णाति इत्यप्यस्ति तर्हि एकत्र गृह्णाति इत्यस्ति चेत् गृह्यते न गृह्णाति इत्यस्ति चेत् न गृह्यते एवं वा तथा नास्ति खलु विकल्पः समानः ऐच्छिकविकल्पः सः तदंशे दृष्टा एवं न वक्तव्यं तथा दृष्टान्तो न ग्राह्यः एतावन्मात्रेण दृष्टान्तः अतिरात्रे समाने अपि ग्रहणपक्षः अग्रहणपक्षश्च भवति तावदेव तावन्मात्रेण दृष्टान्तः वचनद्वयमस्ति आगत्य विकल्पश्च आश्रितः विकल्पे आश्रिते
अनन्तरं यः क्रतुसाद्गुण्यमात्रम् इच्छति तस्य तु ग्रहणं नास्ति। यः क्रतुसाद्गुण्यापेक्षया फले अतिशयम् इच्छति सः ग्रहणं करोति इति तावदेव। तदेवं न तावत् श्रुतिप्रसिद्धिः काचित् प्रधानविषया अस्ति। एवं प्रधानविषये श्रुतिप्रसिद्धिरेव नास्ति। स्मृतिन्यायप्रसिद्धी तु परिहरिष्येते। स्मृतौ प्रसिद्धं खलु, अस्तु श्रुतौ प्रसिद्धिर्नास्त्येव इति इदानीम् अनेकान् सन्दर्भान् परीक्ष्य सः साङ्ख्यः दूरीकृतः। अस्तु श्रुतौ प्रसिद्धिर्नास्ति चेदपि स्मृतौ प्रसिद्धिरस्ति खलु। न न न साङ्ख्यस्मृतौ इत्येव। एवं तत्र गीतादिषु प्रसिद्धिरस्ति, भागवतादिषु प्रसिद्धिरस्ति। बहुत्र पुराणेषु मया एवं दृश्यते, पुराणेषु प्रायेण सृष्टिविवरणकाले आकाशाद्या सृष्टिः नैव उच्यते। इदमेव प्रकृतेर्महत्तत्त्वमहङ्कारः, एतेव शब्दाः। पश्यन्तु, पुराणव्यवहारः तथैव अस्ति। गीतायाम् एवम् अस्ति। तस्मात् एते शब्दाः तु प्रसिद्धाः एव। तैः शब्दैः निर्दिश्यमानपदार्थाः तर्हि कथम् इति तत्र, परन्तु एतावता साङ्ख्यदर्शनमेव तत्र उच्यते इति तु न वक्तव्यं। शब्दास्तु प्रतिभिज्ञायन्ते। वस्तुगत्या किं कृतं, एते शब्दास्तु प्रसिद्धाः एव, परन्तु तान् शब्दान् आदाय कपिलेन मुनिना किञ्चित् दर्शनं सज्जीकृतम् इति वदस्ति। तर्हि ते शब्दाः परिभाषया अन्यत्र प्रयुक्ताः। परिभाषया यदा अन्यत्र प्रयुज्यन्ते तदानीं तद् भिन्नं भवति, तदा तद् ग्रहीतुं न शक्यते। यदा सा परिभाषा नाश्रीयते, ब्रह्मकारणवाद अविरोधिनीं परिभाषां काञ्चन आदाय यदि तान् शब्दान् स्वीकुर्मः तर्हि क्लेशो नास्त्येव। तर्हि तद्विषये अग्रे द्वितीयाध्याये न्यायेन सिद्ध्यति वा इत्यादिकं न्यायपरीक्षा तत्रैव, तत्र विचारयिष्यामः। स्मृतिन्यायप्रसिद्धी तु परिहरिष्येते। समाप्तम्। आम्, अशब्दत्वं प्रतिपादितम्। अग्रेपि अग्रिमम् अधिकरणम् इदानीं कारणत्वेन च आकाशादिषु यथा व्यपदिष्टोक्तेः कारणत्वाधिकरणम्। अत्र पश्यन्तु, प्रतिपादितं ब्रह्मणो लक्षणं कस्मात् संगतिः? जन्माद्यधिकरणात्। जन्माद्यस्येतः इत्यतः संगतिः। प्रसङ्गादितमधिकरणं। प्रतिपादितं ब्रह्मणो लक्षणं प्रतिपादितं च ब्रह्मविषयं गतिसामान्यं वेदान्तवाक्यानाम्। ईक्षत्यधिकरणे ब्रह्मकारणत्वावगतिः, प्रपञ्चस्य सर्वस्य ब्रह्मैव कारणम् इति तु ब्रह्मकारणकत्वं प्रपञ्चस्य, तदवगतिः सर्वासु उपनिषत्सु समाना इति च प्रतिपादितं। तत्र केषाञ्चित् साङ्ख्यादीनां पक्षाः निराकृताः। ब्रह्मणः कारणत्वं सर्वत्र न अवगम्यते, किन्तु अचेतनप्रधानस्यापि तत्र प्रतिपादनमस्ति, कारणत्वेनापि प्रतिपादनमस्ति इत्यादिकं यद्यदुक्तं सर्वं परीक्ष्य निराकृतं। सर्वं परीक्ष्य निराकृतम् इति तु नास्ति, परन्तु न्यायाः व्युत्पादिताः। उक्तैरेव न्यायैः यत्र कुत्रापि भवतां शङ्का अस्ति सा परिहर्तुं शक्यते इत्येव। इतोपि वाक्यानि पश्यन्तु, किम् अत्र अचेतनप्रधानम् उक्तं वा? शङ्का भवेत्। शङ्कायां सत्याम् उक्तैरेव न्यायैः सा वारयितुं शक्यते इति स्थितम्। एवञ्च उपनिषत्प्रतिपाद्यत्वम् अचेतनप्रधानस्य नास्ति इति एतावता निर्णयो जातः इति मन्यताम्। उपनिषत्तात्पर्यविषयत्वं नास्ति, पदतात्पर्यमपि नास्ति, वाक्यतात्पर्यमपि नास्ति, किमपि नास्ति इति निर्णीते। इतः परं पुनः विचारः। प्रतिपादितं च ब्रह्मविषयं गतिसामान्यं वेदान्तवाक्यानां प्रतिपादितं च प्रधानस्य अशब्दत्वं, तत् मया इदानीम् उक्तम्। इदानीं पुनरपि अचेतनप्रधानवादी प्रत्यवतिष्ठते। कथं प्रत्यवतिष्ठते?
इत्युक्ते इतः परं तस्य प्रश्नस्य रीतिः भिन्ना। अस्तु, जगत्कारणं किमिति अस्माभिः सर्वैरपि निर्णेतव्यमस्ति। उपनिषत्सु अचेतनप्रधानस्य जगत्कारणत्वं नोक्तम् इति भवताम् एतावत्पर्यन्तं निरूपणं मया श्रुतम्। अस्तु, तर्हि उपनिषत्सु कस्य जगत्कारणत्वम् उक्तं? ब्रह्मणः एव इति भवतां यः वादः सः अपि अयुक्तः। कुतः? उपनिषत्सु पश्यन्तु, जगत्कारणत्वप्रतिपादकानि अथवा जगत्कारणप्रतिपादकानि सर्वाणि वाक्यानि उपस्थाप्यन्ताम्। इदानीं जगत्कारणप्रतिपादकानि सर्वाणि वाक्यानि अस्य अधिकरणस्य विषयः। तानि वाक्यानि पश्यामश्चेत् तत्र वाक्येषु एकरूपता एव नास्ति। यदि जगत्कारणप्रतिपादकानाम् अथवा जगत्कारणत्वप्रतिपादकानाम् अथवा सृष्टिप्रतिपादकानां तथा पश्यामः, सृष्टिप्रतिपादकानि वाक्यानि आदाय खलु कश्चित् निर्णयः अस्माभिः स्वीकर्तव्यः। आनीयन्तां सर्वाणि सृष्टिप्रतिपादकानि वाक्यानि पश्यामश्चेत् तत्र एकरूपता एव नास्ति। यत् नास्ति नास्ति इति उच्यते। अन्यथा सृष्टिः आम्नायते। एकैकस्मिन् वाक्ये एकैकविधा सृष्टिः उपनिषत्सु उच्यते। तेन किं ज्ञायते इत्युक्ते तत्र तेषां वाक्यानां परस्परविरुद्धत्वात् कञ्चिदपि अर्थं निर्णेतुं तानि वाक्यानि न प्रभवन्ति इति स्थितिरायाति। तात्पर्यं वर्तते चेत् एकरूपेण वक्तव्यं खलु। एकत्र एकरूपेण उच्यते, अन्यत्र अन्यरूपेण उच्यते इत्युक्ते तेषां वाक्यानामेव परस्परं इदानीं यथा अत्र तात्पर्याभावादेव प्राणस्य प्राणमिति वा भवतु, ज्योतिषां ज्योतिः इति वा भवतु इति कुतः एवम् उक्तं? तात्पर्यं नास्ति। यत्किमपि गृह्यताम् इतिवत् जातं। तर्हि वेदान्तवाक्येन यदि दृढः कश्चन निर्णयो लभ्यते तर्हि तत् स्वीकुर्मः। वयं स्मृतिं परिहरिष्यामः, साङ्ख्यस्मृतिम् उपेक्ष्य वेदान्तगोष्ठ्यां प्रविशामः। परन्तु वेदान्तवाक्यानि पश्यामश्चेत् सृष्टिप्रतिपादकानां वाक्यानां एकवाक्यता एव नास्ति, ऐकमत्यमेव नास्ति। यत्किञ्चित् उच्यते इति स्थिते तैः वाक्यैः किमपि निर्णेतुं न शक्यते इति जातं। यदि वेदान्तवाक्यैः सृष्टिविषये जगत्कारणविषये किमपि निर्णेतुं न शक्यते तर्हि किं कर्तव्यं? युक्त्या यः निर्णयः लब्धः सः आदर्तव्यः। युक्तिस्तु तदा उपेक्ष्यते यदा प्रबलश्रुतिविरोधे। श्रुतेः प्राबल्यं कदा? वस्तुविशेषे तात्पर्यसत्त्वे। वस्तुविशेषे तात्पर्यनिर्णयः कदा? वाक्यानाम् एकरूपतायां सत्यां। तदेव नास्ति इत्युक्ते ब्रह्मैव जगत्कारणमिति तु सृष्टिप्रतिपादकवाक्यैः वाक्यपरीक्षया निर्णेतुम् एव न शक्यते। तर्हि युक्त्या यः निर्णयः लभ्यते सः स्वीकर्तव्यः इत्येव। वेदानाम् अप्रामाण्यमिति न, तत्र तात्पर्यं नास्ति इति परिवस्यति। आम्, न एवं मास्तु। मीमांसकाः किं ब्रूयुः? मीमांसकाः किं ब्रूयुः? तद्वत् स्वीकर्तव्यं। किञ्चित् स्तुति अर्थवादः तावदेव। मीमांसकाः यथा वदेयुः तथा कश्चन अर्थवादः इत्येव। सृष्टिरेव प्रलयोत्तरसृष्टिः इति नास्ति एव तेषां रीत्या चेत् ते एतानि वाक्यानि कथं गृह्णीयुः इत्युक्ते तत्र तात्पर्यं नास्ति इत्येव। एवं नास्ति, सृष्टिर्नास्ति प्रलयोपि नास्ति। सृष्टिर्नास्ति इत्यस्य अर्थः कः? कुलालेन घटः न सृज्यते इति न, परमात्मा मूलिका सृष्टिः कापि नास्ति इति। सर्वजगद्विनाशः अनन्तरं क्रमेण सृष्टिः एवं नास्ति इति। अप्रामाण्यं नोच्यते वेदस्य। परन्तु यस्मिन् विषये वैदिकः निर्णयो न लभ्यते तस्मिन् विषये यौक्तिकः निर्णयः आदर्तव्यः। तदनुसारेण वेदवाक्यानि नेयानि। अन्यत् सर्वं वेदोक्तं स्वीक्रियते। एवमेव, तावदेव इति पृष्ट्वा तन्निराकरणं क्रियते। एतदर्थं तर्हि पुनः साङ्ख्यवादः प्रकारान्तरेण आगतः। तन्निराकरणाय इदमधिकरणं
कारणत्वेन च आकाशादिषु यथा व्यपदिष्टोक्तेः इति अत्र आशंका अत्रेदम् आशंक्यते इतः अत्र तत्रेदम् अपरम् आशंक्यते अपरं प्रकारान्तरेण इदानीम् आशंका क्रियते न जन्मादिकारणत्वं ब्रह्मणो ब्रह्मविषयं वा गतिसामान्यं वेदान्तवाक्यानां प्रतिपत्तुं शक्यं तत्र गतिसामान्यादिति ईक्षत्यधिकरणे यदुक्तं तदाक्षिप्यते गतिसामान्यं प्रतिज्ञातं परन्तु परीक्ष्यमाणे गतिसामान्यं नास्ति इति कस्मात् विगानदर्शनात् विगानम् इति एकं पदं विगानं नाम विरुद्धं कीर्तनं गानं नाम कथनं प्रकृते विरुद्धं गानं विगानं परस्परविरोधेन कथनम् इत्यर्थः विवाददर्शनात् इत्यर्थः विरुद्धम् उच्यते विगानदर्शनात् प्रतिवेदान्तं हि अन्या सृष्टिरुपलभ्यते क्रमादिवैचित्र्यात् सृष्टिः एकरूपेण नोच्यते क्रमादिवैचित्र्यं वर्तते तथा हि क्वचित् आत्मनः आकाशः सम्भूतः आकाशादिका सृष्टिः आकाशात् क्रमेण आकाशात् वायुः एवं क्रमेण सृष्टिरुच्यते तैत्तिरीये आत्मनः आकाशः सम्भूतः क्वचित् तेज आदिका छान्दोग्ये तत्तेजो सृजत इति क्वचित् प्राण आदिका स प्राणमसृजत प्राणात् श्रद्धाम् इत्येव आरम्भे एव प्राणः इतरेषां कथा एव नास्ति प्राणमसृजत प्राणात् श्रद्धाम् इति क्वचित् क्रमेणैव लोकानां क्वचित् अक्रमेणैव लोकानाम् उत्पत्तिराम्नायते इत्युक्ते क्रम एव न उच्यते स इमान् लोकान् असृजत इत्येव स इमान् लोकान् सामान्यतः उपस्थापनं कृतम् ऐतरेये इमान् लोकान् इत्येव केन क्रमेण इति नोक्तम् इमान् लोकान् असृजत अम्भो मरीचिर्मरमापः इति एते लोकपराः शब्दाः तस्मात् तत्र क्रमो न विवक्षितः अम्भो मरीचिर्मरमापः इति यथा तथा क्वचित् असत्पूर्विका सृष्टिः पठ्यते असद्वा इदमग्र आसीत् तत्र असद्वा इदमग्र आसीत् तर्हि असत्कारणवादः इव प्रतीयते असद्वा इदमग्र आसीत् ततो वै सदजायत इति असदेवेदमग्र आसीत् तत् सदासीत् तत् समभवत् इति अन्यत्र इति च क्वचित् क्वचित् असद्वादनिराकरणेन सत्पूर्विका प्रक्रिया प्रतिज्ञायते तद्धैके आहुरसदेवेदमग्र आसीत् इत्युपक्रम्य छान्दोग्ये कुतस्तु खलु सौम्य एवं स्यादिति होवाच कथमसतस्सज्जायेत इति सदैव सौम्येदमग्र आसीत् सत्पूर्विका सृष्टिः सत् इति कश्चित् पदार्थः उपस्थापितः क्वचित् सृष्टिकारणत्वेन असत् इति उच्यते क्वचित् सत् इति उच्यते इति क्वचित् इदमपि अस्ति क्वचित् स्वयं कर्तृकैव व्याक्रिया जगतो निगद्यते जगतः व्याक्रिया नाम सृष्टिः स्वयं कर्तृका इति उच्यते कर्ता अन्यो नास्ति स्वयमेव कथं तद्धेदं तर्हि अव्याकृतमासीत् तदित्युक्ते जगत् तत् इदं तर्हि इदं जगत् तदिदं जगत् अव्याकृतमासीत् नामरूपाभ्यामेव व्याक्रियत इति तत् नामरूपाभ्यामेव व्याक्रियत तत् जगत् व्याक्रियत स्वयमेव व्याक्रियत इत्यर्थः इति न तत् न प्रतीयते स्वयमेव व्याक्रियत इति एवम् अनेकथा विप्रतिपत्तेः कोऽपि वादः न ज्ञायते एवं वाक्यानि वर्तन्ते इति सत्यम् आम् एवं तर्हि एवम् अनेकथा विप्रतिपत्तेः वस्तुनि च विकल्पस्य अनुपपत्तेः वस्तुनि विकल्पस्य वस्तु न विकल्पयितुं शक्यते इदम् एकस्य पक्षे एकस्मिन् पक्षे पुस्तकं भवति अन्यस्मिन् पक्षे घटो भवति इति न शक्यते क्रिया चेत् विकल्पयितुं शक्यते अश्वेन वा गच्छति पद्भ्यां वा गच्छति यानेन वा गच्छति इति सम्भवति
वस्तु न विकल्पयितुं शक्यते नाम विकल्प्यते चेत् एकः पक्षः भ्रमो भवति स्थाणुर्वा पुरुषो वा उभयमपि सम्यक् इति न शक्यते खलु स्थाणुरिति भ्रमः अथवा पुरुष इति भ्रमः अतः विकल्पकर्मणि तु तथा न उभयं प्रामाणिकम् एवं वा गम्यताम् इत्युक्ते उभयं प्रामाणिकं कर्मणि विकल्पाः सम्भवन्ति विकल्पादयः सम्भवन्ति वस्तुनि विकल्पो न भवति वस्तुनि इत्युक्ते कर्मभिन्ने इत्येव तात्पर्यं किं विकल्पयितुं शक्यते कर्मैव लोके विकल्पयितुं शक्यते नाम द्वयमपि प्रामाणिकम् इति व्याकरणे विकल्पः विधीयते खलु तन्न तत् सत्यं तद् विकल्पसंज्ञा विभाषा संज्ञा विधीयते विकल्पेन रूपद्वयं तर्हि वस्तुनि विकल्पो वा सः न शब्दे विकल्पो नाम वस्तुनि विकल्पो न न एवमपि प्रयोक्तुं शक्यते एवमपि प्रयोक्तुं शक्यते इति प्रयोगक्रियामादाय विकल्पः शुद्ध यु उपास्यः इत्यपि वक्तुं शक्यते यु उपास्यः इत्यपि वक्तुं शक्यते इत्युक्ते प्रयोगे विकल्पः कर्मण्येव विकल्पः वस्तुनि विकल्पो न भवति तर्हि अत्र किं अपेक्षते चेत् एवं कल्पयितुं शक्यते किञ्चित् क्रियामादाय सृष्टिक्रिया इति स्वीकृत्य एकस्मिन् कल्पे ब्रह्मणः सकाशात् सृष्टिः एकस्मिन् कल्पे तत्रापि आकाशपूर्विका सृष्टिः अन्यस्मिन् कल्पे तेज आदिका सृष्टिः भवति एवं कल्पयितुं शक्यते परन्तु सापि अगतिका गतिः खलु तथा तात्पर्यं न प्रतीयते इत्येव विकल्पानुपपत्तेः न वेदान्तवाक्यानां जगत्कारण अवधारणपरता न्याय्या तस्मात् जगत्कारणं किम् इत्यत्र एवं तात्पर्यनिर्धारणमेव न शक्यते वेदान्तवाक्यानां यदि एकरूपता वर्तते तर्हि स्यात् निर्णयः तदेव नास्ति इति कृत्वा वेदान्तवाक्यान्यादाय सृष्टिकारणं निर्धारयितुं नैव शक्यते इति वेदान्तवाक्यानां जगत्कारणावधारणपरता जगत्कारणं किम् इत्यस्य विषये अवधारणं निश्चयः तत्परत्वं वेदान्तवाक्यानां न शक्यते वक्तुं परता न न्याय्या स्मृतिन्यायप्रसिद्धिभ्यां तु कारणान्तरपरिग्रहो न्याय्यः स्मृतौ चेत् स्मृतिश्चेत् साङ्ख्यस्मृतिः तत्र तु मतभेदो नास्ति प्रकृतेर्महान् ततोऽहङ्कारः तस्मात् इत्येव तत्र मतभेदः एव नास्ति तस्मात् न्यायोपि तत्र वर्तते इति स्थिते तत्रोक्तमेव कारणं परिग्राह्यम् इति पूर्वपक्षः एवं प्राप्ते ब्रूमः सत्यपि प्रतिवेदान्तं सृज्यमानेषु आकाशादिषु क्रमादिद्वारके विगाने न स्रष्टरि किञ्चित् विगानमस्ति इति भो भवता प्रदर्शितेषु वाक्येषु तत्र सृष्टिक्रमे विगानं वर्तते विगानं नाम विरुद्धं कथनं सृष्टिक्रमविषये अस्ति आकाश आदिका तेज आदिका इत्यादि क्रमं विना उक्तम् इत्यादि वर्तते परन्तु इदं सृष्टिक्रमे खलु भवता उक्तं विगानं वर्तते न तु स्रष्टरि विगानं नास्ति नास्ति परमात्मनैव स्रष्टृत्वं छान्दोग्येपि उच्यते तैत्तिरीयेपि उच्यते ऐतरेऽपि उच्यते प्रश्नेऽपि उच्यते इति कृत्वा स्रष्टरि विगानं नास्ति मम तु तद् अपेक्षते इदानीं सत्यं तत् वस्तुगत्या स्रष्टरि सत्यम् इदानीं सिद्धान्तस्य आरम्भे एतावन्मात्रम् उच्यते अग्रिमं सूत्रं तदर्थमेव इदम् आपाततः उक्तम् आरम्भे पठितानि वाक्यानि पश्यामश्चेत् तत्र स्रष्टरि विगानं नास्ति तत्र सृष्टिक्रमे एव विगानं सृष्टिक्रमे यद् विगानं तद्विषये पश्चात् वदिष्यामः
उभयमपि वदिष्यामः इत्येव। सृष्टिक्रमे यद्विगानं तत् द्वितीयाध्याये वियत्पादः इत्यस्ति। तत्र सृष्टिक्रमे यद्विगानं तत्परिहारार्थं न्यायचिन्ता कृता अस्ति। तर्हि सृष्टिक्रमविषयकं विगानं तत्र परिहरिष्यते। अत्र तु स्रष्टरिविगानमस्ति वा? स्रष्टा निर्णेतुं न शक्यते एभिर्वाक्यैः इति खलु भवता उच्यते। तत् कदा भवता आपादयितुं शक्यते? यदि स्रष्टरिविगानं स्यात्, विरुद्धाभिप्रायः स्यात्। तथा तु नास्ति। स्रष्टा तु परमात्मा इत्येव सर्वासु उपनिषत्सु उच्यते। तस्मात् जगत्स्रष्टृत्वं कस्य इति विषये मतभेदाभावात् परमात्मा इत्येव निर्णीयते इत्युक्तम्। वस्तुगत्या भवता यथा पृष्टम् अन्तिमानि वा कानिचित् वाक्यानि उदाहृतानि पूर्वपक्षिणा। असद्वा इदम् आसीत् इति, असत्पूर्विका सृष्टिः, सत्पूर्विका सृष्टिः, स्वयं सृष्टिः एतदुक्तम्। इदं तु स्रष्टरि एव विगानमस्ति खलु इति तत् वक्तव्यं। तत् परिहाराय एव अग्रिमं सूत्रम् अत्रैव तत् परिहरिष्यते। समाकर्षात् तत्र अवतारिकां पश्यतु। समाकर्षात् इत्यस्य यत् पुनः कारणविषयं विगानं दर्शितं। कारणविषय भोः कारणविषयं विगानमपि अस्माभिः दर्शितमेव किल इति सत्यं। तद् इदानीं परिहरिष्यते इति अग्रिमं सूत्रं तदर्थमस्ति। तस्मात् इदानीं तद् न चिन्त्यताम्। इदानीं तु सृष्टिक्रमविषयक विगानप्रयुक्तं यत् स्रष्टरिविगानं भवता आरोपितं तत्परिहारार्थं प्रथमं सूत्रम्। इदानीं सूत्रं योजयित्वा अद्य समापयामि। कारणत्वेन च आकाशादिषु यथा व्यपदिष्टोक्तेः इति सिद्धान्तसूत्रमेव एतत्। कारणत्वेन च आकाशादिषु यथा व्यपदिष्टोक्तेः कः पश्यन्तु। आकाशादिषु कारणत्वेन यः यथा व्यपदिष्टः तैत्तिरीये परमात्मा यथा व्यपदिष्टः तथैव अन्यत्रापि तस्य व्यपदेशो वर्तते। तैत्तिरीये इति नास्ति। यत् आकाशादिषु कारणत्वेन इत्युक्ते झटिति तैत्तिरीयम् उपस्थितं भवति इति कृत्वा तैत्तिरीयादिषु यस्यां कस्याञ्चित् शाखायां का सृष्टिक्रमादौ विगानं भवतु नाम सृष्टिकारणत्वेन यः यथा व्यपदिष्टः सः तथैव सर्वासु शाखासु व्यपदिश्यते। यथा व्यपदिष्टस्य उक्तेः उच्यमानत्वात् शाखान्तरेपि एकस्यां शाखायां जगत्स्रष्टा यथा यः व्यपदिश्यते स एव अन्यत्रापि शाखायां तथैव व्यपदिश्यते। सृष्टिकारणत्वेन स एव व्यपदिश्यते, सृष्टिकारणत्वेनैव व्यपदिश्यते इति दृश्यते। तस्मात् स्रष्टृविषये विगानं नास्ति इति उक्त्वा सिद्धान्तः क्रियते। उक्त्वा तस्यैव सृष्टिकारणत्वम् उक्तम्। तथापि सर्वासु उपनिषत्सु तथैव इति सूत्रं तथा योजनीयं। सत्यपि प्रतिवेदान्तं सृज्यमानेषु आकाशादिषु क्रमादिद्वारके विगाने सत्यपि इति तत्र योजनीयं। प्रतिवेदान्तं सृज्यमानेषु आकाशादिषु क्रमादिद्वारे विगाने सत्यपि इति आरम्भे अस्ति। सत्यपि न स्रष्टरि किञ्चित् विगानमस्ति। स्रष्टृविषये विरुद्धाभिप्रायो नास्ति। कुतः? यथा व्यपदिष्टोक्तेः यथाभूतो ह्येकस्मिन् वेदान्ते सर्वज्ञः परमेश्वरः सर्वात्मा एकः अद्वितीयः कारणत्वेन व्यपदिष्टः। यत्किमपि वेदान्तः स्वीक्रियतां तत्र यथा व्यपदिष्टः तथा भूत एव वेदान्तान्तरेष्वपि व्यपदिश्यते। तद्यथा सत्यं ज्ञानमनन्तं ब्रह्म इति अत्र तावत् ज्ञानशब्देन परेण च तद्विषयेण कामैदृत्ववचनेन च चेतनं ब्रह्म एवं खलु। ज्ञानशब्देन कामैदृत्ववचनेन च चेतनं ब्रह्म कारणत्वेन उपस्थापितम् इति स्पष्टं वर्तते। चेतनं ब्रह्म न्यरूपयत् अपरप्रयोज्यत्वेन ईश्वरं कारणं न्यरूपयत् इति समापनीयं। निरूपयत्
अपरप्रयोज्यत्वेन ईश्वरं कारणम् अब्रवीत् अपरप्रयोज्यत्वेन इत्युक्ते परप्रयोज्यत्वेन न स्वातन्त्र्येण इत्यर्थः स्वातन्त्र्येण ईश्वरं कारणम् अब्रवीत् अपरप्रयोज्यत्वेन स्वातन्त्र्येण ईश्वरस्य कारणत्वम् उक्तम् न तु अचेतनप्रधानस्य तद्विषयेण परेण आत्मशब्देन तद्विषयेण परेण आत्मशब्देन परेण आत्मशब्देन इत्युक्ते आत्मनः आकाशः सम्भूतः इत्यत्र आत्मशब्देन आत्मशब्दोऽपि तत्परे एव खलु ग्राह्यः न तु जीवात्मपरः अन्यपरो वा आत्मशब्दः कयाचित् व्युत्पत्त्या अचेतनप्रधानपरः इत्यपि सः ब्रूयात् व्यापकत्वात् आत्मा अचेतनप्रधानमेव अत्र आत्मा इति शब्देन उच्यते आत्मनः आकाशः सम्भूतः इति तु अचेतनप्रधानपूर्विका एव सृष्टिः इति तेन न वक्तव्यं कुतः अत्र आत्मशब्दस्तु चेतनपरः इति तु पूर्वोक्तेन लिङ्गेन ज्ञायते इति तद्विषयेण इव परेण आत्मशब्देन शरीरादिकोशपरम्परया च अन्तरनुप्रवेशेन च सर्वेषाम् अन्तः प्रत्यगात्मानं निरधारयत् सर्वान्तरम् आत्मतत्त्वं ब्रह्मतत्त्वं निर्धारितमस्ति निरधारयत् बहुस्यां प्रजायेय इति च आत्मविषयेण बहुभवनानुशंसनेन सृज्यमानानां विकाराणां सृष्टुरभेदम् अभाषत सृज्यमान अभेदेन अहमेव बहुस्याम् इति कथनेन उपादानत्वं सूचितं बहुभवनानुशंसनेन सृज्यमानानां विकाराणां सृष्टुरभेदम् अभाषत सृष्टुरपेक्षया अभिन्ना इयं सृष्टिः इत्युक्ते कोऽर्थः उपादानमुपादेय भावेन भिन्ना भिन्ना इत्यर्थः तदात्मभूता सृष्टिः उपादानत्वं सूचितं बहुस्यां प्रजायेय इति च आत्मविषयेण बहुभवनानुशंसनेन सृज्यमानानां विकाराणां सृष्टुरभेदम् अभाषत तथा इदं सर्वम् असृजत यदिदं किञ्च इति च समस्तजगत्सृष्टिनिर्देशेन प्राक् सृष्टेरद्वितीयं सृष्टारम् आचष्टे इदं सर्वम् असृजत यदिदं किञ्च इति समस्तजगत्सृष्टिनिर्देशेन समस्तजगतां सृष्टिरुक्ता तर्हि सृष्टेः पूर्वम् अयमेव एकः अद्वितीयो वर्तते इति तस्य अद्वितीयं सृष्टारम् आचष्टे यदत्र यल्लक्षणं ब्रह्म जगत् कारणत्वेन विज्ञातं तल्लक्षणमेव अन्यत्रापि विज्ञायते इति अद्य समापयामि इत्युक्ते किं जातम् एतावता इत्युक्ते यादृशं ब्रह्मस्वरूपम् अद्वितीयं सर्वज्ञं सर्वशक्ति चेतनं स्वतन्त्रं जगत्कारणम् एकस्यां शाखायां प्रतिज्ञायते तथैव अन्यत्रापि शाखायां ज्ञायते इति उपपादनाय एतावदुक्तम् स्वकामेत चेतनत्वग्राहकं चेतनत्वे लिङ्गम् अस्तु